मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। गतपाठे अस्माभिः यत् पठितं तद् एकवारं स्मरामः। गतपाठे स्त्रियाः पुंवदभाषितपुंसकादनुं समानाधिकरणे स्त्रियामपूर्णी प्रियादिषु इति सूत्रस्थः विचारः कृतः। स एव विचारः अधुनापि अनुवर्तमानः वर्तते। तत्र च त्रिपदबहुव्रीहौ अस्माभिः पुंवद्भावव्यवस्था ज्ञाता। त्रिपदबहुव्रीहावपि यत्र पूर्वपदं द्वन्द्वसमासस्थं भवति तत्र पदद्वयस्यापि पुंवद्भावः भवति, जरच्चित्रगुः इति प्रयोगः भवति इति पठितम्। अपि च कर्मधारयोत्तरपदे बहुव्रीहौ अपि तत्र विशिष्टा व्यवस्था दृष्टा। तत्रापि पदद्वयस्यापि पुंवद्भावः भवति। उदाहरणं तत्र दीयते चित्रजरद्गवीकः इति। एवं च तत्र उदाहरणद्वयम् अस्माभिः विशिष्य त्रिपदबहुव्रीहौ पुंवद्भावव्यवस्था सम्बद्धं दृष्टम्। ततः प्रत्युदाहरणानि दृष्टानि। स्त्रियाः इति पदं कुतः सूत्रे वर्तते, तस्य किं प्रयोजनं, भाषितपुंसकात् इति पदस्य किं प्रयोजनं, अनूङ् इति पदस्य किं प्रयोजनं, समानाधिकरणे इत्यस्य पदस्य किं प्रयोजनं, ततश्च स्त्रियाम् इति पदस्य किं प्रयोजनम् इति प्रत्युदाहरणानि आदाय अपि अस्माभिः तत्तत् प्रत्युदाहरणं दृष्ट्वा विचारः कृतः। ततः परं तत्र स्त्रियाः पुंवद्भाषित इति सूत्रे तत्र निषेधः यः उक्तः वर्तते अपूर्णी प्रमाण्योः, तस्य निषेधस्य अस्माभिः आरम्भः कृतः। तत्र पूर्णि प्रत्यये परतः विशेषः कश्चन आसीत् इति कृत्वा सः विशेषः समासान्तः अप्रत्ययः, अतः अपूर्णी प्रमाण्योः इति अप्रत्ययविधायकं सूत्रमपि तत्र अस्माभिः पठितं। समासान्ताः इति अधिकारस्थं तत्सूत्रं भवति। पूर्णार्थकप्रत्ययान्तं यत् स्त्रीलिङ्गं तदन्तात् प्रमाण्यन्ताच्च बहुव्रीहेः अप्स्यात् इति सूत्रार्थः दृष्टः। ततश्च कल्याणी पंचमी यासां रात्रिणां ताः कल्याणी पंचमाः रात्रयः इति उदाहरणमपि अस्माभिः साधितम्। तत्र च पंचमी इति शब्दे पूर्णप्रत्ययान्ते शब्दे परतः कल्याणी इत्यस्य स्त्रियाः पुंवद्भाषित इत्यनेन सूत्रेण यः पुंवद्भावः प्राप्यते तस्य निषेधः तस्मिन्नेव सूत्रे अपूर्णी प्रियादिषु इति पदेन क्रियते। अतः कल्याणी पंचमा इत्यत्र पंचमा इति तु अप्रत्यान्ततया श्रूयते। वस्तुतः ततः पूर्वं तत्र पंचमी इति पदं भवति। तत्सर्वमपि अस्माभिः सः सर्वोऽपि प्रक्रियाभागः अस्माभिः गतपाठे विचारितः। तत्र व्याख्यात्र कश्चन विचारः आरब्धः वर्तते। सर्वादीनि सर्वनामानि इत्यत्र सर्वादीनि इति पदे तद्गुणसंविज्ञानबहुव्रीहिः इति यादृशः विचारः तत्र अस्माभिः पठितः, तादृश एव विचारः प्रकृतेऽपि व्याख्यात्र क्रियमाणः वर्तते। तत्र एवं रीत्या पक्षम् उत्थापितवान्, पूर्वपक्षम् उत्थापितवान्। पूर्वपक्षं यावत् अस्माभिः गतपाठे
पठितम् अस्ति तत्पूर्वपक्षम् एकवारं संस्मृत्य पुनः उत्तरपक्षत्वेन तस्य समाधानपक्षम् अपि पश्यामः। कथम् आरब्धवान्? ननु पञ्चमी रात्रिः अन्यपदार्थप्रविष्टा वा न वा? नाद्यः तस्याः समस्यमानपदार्थत्वेन तदन्यत्व अनुपपत्तेः इति। ततः उक्तवान् नान्त्यः पञ्चम्याः रात्रेः अन्यपदार्थप्रवेशाभावे कल्याणी पञ्चमा इति समासात् पञ्चमीं रात्रिं विना चतुर्णामेव अथवा चतुस्रणां रात्रिणाम् एव बोधनापत्तौ पञ्चमपदस्य असङ्गत्यापादनात् इति चेत् सत्यम्। नाम पक्षद्वयेपि तत्र विप्रतिपत्तिः प्रकटिता। नाम पञ्चमी तत्र यद्वर्तते तस्य अन्यपदार्थे निवेशः कर्तव्यः वा न वा इति पृष्ट्वा तस्य समाधाने तत्र उच्यमानं वर्तते। किम्? पञ्चानां रात्रिणाम् उद्भूतावयवभेदः समुदायः एव अन्यपदार्थः वर्तते। पश्यन्तु, अयं समानतया अयं विचारः सर्वादीनि सर्वनामानि इत्यत्रापि विचारितः वर्तते। अतः वयं तत्र यदि एकवारं पठित्वा अत्र आगच्छामः ध्यानेन, तर्हि अत्रत्यस्य विचारस्य अवगमनाय तत्र एकः निमेषः अपि नापेक्षितः। कुतः? यतः पूर्वमेव सः विचारः तत्र विचारितः भवति इति कृत्वा। भवतु नाम अस्तु, किं कथयति? पञ्चानां रात्रीणां नाम पञ्चरात्रयः याः वर्तन्ते तासाम् उद्भूतावयवभेदः उद्भूतावयवभेद नाम तत्र उद्भूताः सन्ति ये अवयवाः कासां रात्रीणां। यथा पञ्चानां रात्रीणां पञ्च अवयवाः जाताः खलु। प्रथमा रात्रिः इति एकः अवयवः, द्वितीया रात्रिः द्वितीयः अवयवः, तृतीया रात्रिः, चतुर्थी रात्रिः, पञ्चमी च रात्रिः इति। तर्हि उद्भूतावयवभेदः समुदायः एव। तत्र सः समुदायत्वेनैव परिगण्यते खलु। अतः पञ्चानां रात्रीणां तत्र समुदायः तत्र अन्यपदार्थत्वेन परिगण्यते। अपि च सः समुदायः उद्भूतावयवः भेदः उद्भूतावयवभेदः वर्तते। नाम उद्भूताः अवयवाः नाम उद्भूतैः अवयवैः भेदः गम्यमानः वर्तते यस्मिन् समुदाये। भेदः नाम एषः समुदायः वर्तते। समुदायस्य एते पञ्चभागाः वर्तन्ते। नाम इमाः पञ्चरात्रयः पञ्चभागाः वर्तन्ते। अस्ति सः समुदायः। अन्यपदार्थप्रधानस्तु कश्चन पञ्चानां रात्रीणां समुदायः एव वर्तते। अतः तत्र कल्याणी पञ्चमा रात्रयः इति उदाह्रियते उपरि। अतः यासां रात्रीणां पञ्चमी कल्याणी वर्तते ताः इमाः पञ्चरात्रयः इत्यर्थः तस्य अवगन्तव्यः। अथवा या काः अपि रात्रयः वर्तन्ते तासाः पञ्चमी कल्याणी वर्तते इति। तत्र पञ्चानां समुदायः अन्यपदार्थः भवति इति। नाम अन्यपदार्थत्वेन तत्र अन्यपदार्थेऽपि पञ्चविषयाः वर्तन्ते। पञ्चविषयाः ते पञ्चरात्रिरूपाः वर्तन्ते। ताः च रात्रयः तत्र उद्भूताः अवयवरूपाः वर्तन्ते। नाम समुदाये अपि अवयवाः उद्भूताः भवन्ति, उत्पन्नाः भवन्ति इति। तत्र पञ्चम्याः रात्रेः प्रवेशे अपि कस्मिन् तत्र नाम तत्र इत्यनेन किं ग्राह्यं? तत्र इत्यनेन समुदायः ग्राह्यः। तस्मिन् समुदाये पञ्चम्याः रात्रेः प्रवेशे अपि नाम तत्र यदि पञ्चमी रात्रिः प्रविष्टा चेदपि तद्घटितसमुदायस्य
अन्यपदार्थत्वं न विरुध्यते भवतु नाम सा तस्मिन् समुदाये सा पंचमी रात्रि परन्तु यः समुदायः अस्ति अन्यपदार्थत्वेन कः गृह्यमाणः वर्तते अन्यपदार्थत्वेन समुदायः गृह्यमाणः वर्तते अतः तस्य समुदायस्य अन्यपदार्थत्वं न विरुध्यते एवं खलु तस्य अन्यपदार्थत्वं तु वर्तते एव भवतु नाम तत्र रात्रेः अपि अन्तर्भावः पञ्चम्याः रात्रेः अपि अन्तर्भावः अग्रे कथयति समुदायस्य अवयवापेक्षया अन्यत्वात् कुतः अन्यपदार्थत्वं वर्तते नाम यः समुदायः वर्तते सः समुदायः कञ्चन एकम् अवयवस्य कस्यचित् एकस्य अवयवस्य अपेक्षया अन्यः भवति समुदायः अन्यः समुदायगतः अवयवः अन्यः यद्यपि अवयवस्य अन्तर्भावः समुदाये एव वर्तते अङ्गीकुर्मः परन्तु तेन एकेन एव तु समुदायः न खलु निर्मितः भवति समुदायस्तु ताभिः पञ्चभिरपि रात्रिभिः निर्मितः भवति इति अतः समुदायस्य अन्यपदार्थत्वं प्रकृते वर्तते एव अग्रे उच्यते रात्रयः इति बहुवचनं तु अवयवबहुत्वापेक्षम् तत्र उपरि उक्तं मूले उदाहरणं किं कल्याणी पञ्चमाः रात्रयः इति तत्र रात्रयः इति बहुवचनत्वं यद् अपेक्षित यद् प्रयुक्तं तद् अवयवस्य नाम तस्मिन् समुदाये बहवः अवयवाः वर्तन्ते ते रात्रिरूपाः अवयवाः वर्तन्ते इति तद् अवयवस्य बहुत्वापेक्षत्वं भजते बहुत्वं प्रकटनाय तत्र नाम समुदायेऽपि बह्व्यः रात्रयः वर्तन्ते इति कथनाय तत्र बहुवचनत्वम् उदाहरणे प्रयुक्तं वर्तते इति अतः तत्र अन्ततो गत्वा कः सिद्धान्तः अस्माभिः किं ज्ञातम् एतावता आपत्तिः का आसीत् समाधानं च किं लब्धम् एतावता इति चेत् आपत्तिः आसीत् पुनः उच्यते नाम कल्याणी पञ्चमा रात्रि कल्याणी पञ्चमी यासां रात्रीणां तत्र पञ्चमी शब्दः विग्रहे खलु श्रूयते पञ्चमी शब्दः समस्य पञ्चमी इति पदं समस्यमानपदं वर्तते तस्य अन्यपदार्थत्वे कथं तत्र अन्तर्भावः कथं तत्र कुतः यतः अन्यपदार्थः वर्तते समुदायरूपः तत्र पञ्चमी रात्रि अपि अन्तर्भवति खलु यथा सर्वादीनि अथवा सर्वादिगणः सर्व आदौ यस्य गणस्य सह सर्वादिः तत्रापि बहुवचनत्वं तत्रापि बहुव्रीहिः वर्तते अन्यपदार्थप्रधानत्वं वर्तते परन्तु सर्वशब्दः यः वर्तते सः शब्दः अन्यपदार्थे अपि अन्तर्भवति अत एव सर्वशब्दस्यापि तत्र सर्वनामसंज्ञा भवति खलु तद्वद् अत्रापि या पञ्चमी रात्रि वर्तते तथा सा समुदाये वर्तते खलु अतः समुदाये अस्ति इति कृत्वा तस्य समुदायस्य समुदाये अस्ति पञ्चमी इति कृत्वा तर्हि अन्यपदार्थप्रधानत्वं कथम् इति तत्र उच्यते भोः उद्भूतरूपा एषा या पञ्चमी रात्रिः वर्तते सा अन्यपदार्थे प्रविष्टा स्यान्नाम परन्तु अन्यपदार्थत्वेन अत्र भवता किं गृहीतम् अन्यपदार्थेन प्रकृते समुदायः ग्राह्यः समुदायः भिन्नः समुदायस्य एकदेशरूपः उद्भूतरूपा या तत्र रात्रि अस्ति पञ्चमी सा पञ्चमी भिन्ना वर्तते अतः दोषो नास्ति प्रकृते रात्रिः अन्यपदार्थत्वेन न ग्राह्या भवता प्रकृते समुदायः एव अन्यपदार्थत्वेन ग्राह्यः तेन तु दोषः नास्ति एषैव च व्यवस्था तद्गुणसंविज्ञान बहुव्रीहिः इत्युच्यते एवं खलु नाम तस्य बहुव्रीहि समासे विद्यमानस्य पदस्य संविज्ञानं गुणसंविज्ञानं यदा अन्यपदार्थे अपि अनुभूयते संविज्ञानं तस्य तत्रापि प्रवृत्तिः यदा ज्ञायते तदा नाम समस्यमानपदेषु अन्यपदार्थकोटौ यदा कश्चन पदार्थः समस्यमानपदं यदा अन्यपदार्थे प्रविष्टं भवति तदा तद्गुणसंविज्ञान बहुव्रीहिः उच्यते अतः अत्रापि तद्गुणसंविज्ञान बहुव्रीहिः वर्तते तत्रापि तद्गुणसंविज्ञान बहुव्रीहिः वर्तते सर्वादीनि इत्यत्र एवं यत्र समस्यमानपदानां सुतराम् अन्यस्मिन् पदार्थे नाम अन्यपदार्थे प्रवेशः न भवत्येव सः तु तर्हि तत्र अतद्गुणसंविज्ञान बहुव्रीहिः इति उच्यते
खलु। अतः अग्रे कथयति किम्, यथा चैतत् तथा सर्वनाम संज्ञा सूत्रे प्रपञ्चितम्। नाम यथा इदं वर्तते तथा सर्वादीनि सर्वनामानि इति संज्ञा सूत्रे अस्माभिः प्रपञ्चितं, तत्र विस्तरेण चर्चा कृता इति अत्र कश्चन विचारः। यद्यपि अत्र प्रकृते मूलेन उक्तः, परन्तु मूलेन सम्बद्धः अयं विचारः अत्र सूत्रकारेण प्रतिपादितः इत्यर्थः। भवतु तदिदानीं वयम् अग्रे सरामः। अग्रे किमुच्यते अधुना इति चेत् तत्र कथयति, अथ प्रमाण्यन्तात् अव्विधेः उदाहरणमाह। इदानीं प्रसङ्गवशात्, नाम सूत्रे प्रमाणी इति शब्दः आगतः खलु, अतः तस्य अव्विधेः उदाहरणं वक्तव्यं। यद्यपि निषेधे तु प्रमाणी शब्दः न उक्तः, क्व स्त्रियाः पुंवद्भाव इत्यस्मिन् सूत्रे यः निषेधपक्षः वर्तते तत्र तु अपूर्णी प्रियादिषु इति उक्तं वर्तते। तत्र प्रमाणी शब्दविषये नोक्तं वर्तते, परन्तु प्रकृते अपूर्णी प्रमाण्योः इति सूत्रे पूर्णप्रत्ययान्तस्य व्यवस्था तत्र उक्ता। नाम पूर्णप्रत्ययान्ते परे स्त्रीलिङ्गे पुंवद्भावनिषेधः उक्तः इति कृत्वा तत्र अपूर्णी प्रमाण्योः इति अप्रत्ययस्य अपेक्षा आसीत् इति कृत्वा इदं सूत्रम् आरब्धम्। अतः तत्र प्रमाणी शब्दविषयस्य अपि व्यवस्था इदानीं तत्र आनुषङ्गिकतया अत्र उपस्थिता वर्तते। अतः तद्विषये अपि चर्चा क्रियते। यद्यपि तत्र निषेधविषये तु तत्र नाम सम्बन्धः नास्ति। अस्तु, भवतु। किमुदाहरणम् इति चेत्, स्त्रीप्रमाणी यस्य सः स्त्रीप्रमाणः इति बहुव्रीहिः खलु। अयञ्च विग्रहः मूले एव उक्तः वर्तते। तर्हि स्त्री सु प्रमाणी सु इति अलौकिकविग्रहः अनेकमन्यपदार्थे इत्यनेन समासः प्रातिपदिकसंज्ञा सुबलुक् स्त्री प्रमाणी इति लभ्यते। तत्र कथयति, प्रमाणशब्दः अत्र कारणल्युडन्तः विशेष्य निघ्नः प्र उपसर्गपूर्वक मा इति धातोः करणार्थे ल्युट् प्रत्ययः क्रियते। का स्थितिः? प्र मा यु। यु इत्यस्य स्थाने अनादेशः क्रियते। प्र मा अन णत्वं प्रमाण इति सिद्ध्यति। सः शब्दः विशेष्य निघ्नः। स्त्री प्रमाणी यस्य, तर्हि स्त्री प्रमाणी इत्यत्र स्त्री इति विशेष्यपदं, प्रमाणी इति विशेषणपदं भवति। अतः तत्र प्रमाण इति मूलशब्दः भवति। स च टिदन्तः वर्तते, नाम ल्युडन्तः वर्तते। ल्युट् च टित्, अतः टिदन्तत्वं तस्य शब्दस्य वर्तते, टित् प्रत्ययान्तं तस्य शब्दस्य वर्तते। अतः किं कथयति? टित्वा ज्ञीप्, टित्वा तत्र ज्ञीप् प्रत्ययः भवति। अतः प्रमाण इ, प्रमाण इत्यत्र अकारस्य लोपः यस्य इति च इत्यनेन प्रमाण इ, प्रमाणी इति आयाति। एवं खलु। एवं रीत्या प्रमाण इति शब्दः सिद्ध्यति इत्यर्थः। तत्र कथयति, बहुव्रीहौ सति अप्रत्यये यस्येति च इति इकारलोपे, बहुव्रीहौ इदानीं केन सूत्रेण? अपूर्णी प्रमाण्योः इत्यनेन सूत्रेण अप्रत्ययः। का स्थितिः जाता? स्त्री प्रमाणी अप् इत्यवस्थायां यस्येति च इत्यनेन इकारलोपः। स्त्री प्रमाण अ, स्त्री प्रमाण इति रूपं भवति पुल्लिङ्गे। एवं खलु। तत्र उच्यते, पूर्वपदस्य तु
नित्यस्त्रीलिङ्गत्वात् पूर्वपदं किं वर्तते स्त्री इति वर्तते तस्य नित्यस्त्रीलिङ्गत्वात् अभाषितपुंसकत्वात् न पुंवत्वप्रसक्तिः इति स्त्रीत्वे प्रवृत्तिनिमित्तकत्वं स्त्रीत्वं तच्च तत्प्रवृत्तिनिमित्तकत्वं पुमांसं न भाषते पुरुषं न भाषते पुल्लिङ्गं न भाषते इति कृत्वा अभाषितपुंसकत्वं स्त्रीशब्दस्य भवति अतः तत्र स्त्रीशब्दस्य पुंवद्भावः न भवति पुंवद्भावाय अवसरः एव नास्ति अतः पुंवत्वस्य प्रसक्तिः प्रकृते न भवति स्त्रीप्रमाणः इत्येव तत्र रूपं प्रयुज्यते इत्यर्थः एवं खलु एतावान् विशेषः तत्र वर्तते प्रमाण्यन्तत्वे प्रमाणी शब्दान्तस्य प्रमाणी इति शब्दान्तात् बहुव्रीहेः अबन्तस्य शब्दस्य एवं खलु इतोपि स्त्रियाः पुंवद्भाषित इति सूत्रस्थः विचारः अवशिष्यते अतः अवशिष्टस्य विचारस्य तत्र नाम स्त्रिया पुंवद् इति इत्यत्र निषेधविचारः यः वर्तते पुंवद्भावविचारस्तु एतत् सूत्रगतः सर्वोऽपि समाप्तः परन्तु तस्मिन् सूत्रे निषेधप्रपञ्चं यदुक्तम् अपूर्णी प्रमाण्योः तत्र सः निषेधप्रपञ्चः इतोपि न समाप्तः वर्तते तस्य सम्बन्धः इतोपि अग्रे गमिष्यति अतः तत् निषेधप्रसङ्गे एव तत्र अग्रे वार्तिकम् एकं पठ्यते वार्तिकम् एवम् अस्ति कथं पुंवद्भावप्रतिषेधो प्रत्ययस्य अप्रत्ययस्य मेलनेन पठामि चेत् पुंवद्भावप्रतिषेधो प्रत्ययस्य प्रधानपूरण्यामेव इति पुंवद्भावप्रतिषेधः पुंवद्भावस्य प्रतिषेधः पुंवद्भावप्रतिषेधः अप्रत्ययस्य नाम अप्रत्ययान्तस्य इति प्रत्ययग्रहणे तदन्ताः ग्राह्या इति कृत्वा अप्रत्ययान्तस्य इति आयाति प्रधानपूरण्यामेव नाम यत्र प्रधानापूरणी भवति न तु गौणापूरणी भवति अतः प्रधानपूरण्यां सत्यामेव पुंवद्भावप्रतिषेधः अवगन्तव्यः वक्तव्यः इत्यर्थः यथा अस्माभिः कल्याणी पञ्चमा रात्रयः इत्यत्र पुंवद्भावप्रतिषेधः कृत एव तत्र पञ्चमी इति पूर्णी या वर्तते नाम पञ्चमी इति पूर्णी संख्या या वर्तते सा प्रधाना वर्तते नाम सति बहुव्रीहे अपि तस्याः गौणत्वं नास्ति प्राधान्यमेव अस्ति कुतः अन्यपदार्थप्रविष्टत्वात् अन्यपदार्थत्वं तु साक्षात् न परन्तु अन्यपदार्थप्रविष्टत्वात् प्राधान्यं वर्तते तत्सर्वं व्याख्यात्र विस्तरेण व्याख्यास्यते एवं किल अस्तु वार्तिकस्य अर्थः अस्माभिः कृत एव व्याख्यात्रापि उच्यमानं वर्तते किम् उच्यमानं वर्तते चेत् किं कथयति स्त्रियाः पुंवद् इति सूत्रे अपूर्णी प्रमाण्योः इति सूत्रे च अपूर्णी प्रमाण्योः इति सूत्रे च प्रधानपूर्णी ग्रहणं कर्तव्यम् इति भावः नाम उभयत्रापि पूर्णी नाम कीदृशी प्रधानापूर्णी या भवति सा एव तस्यां परतः एव पुंवद्भावप्रतिषेधः वक्तव्यः यत्र तु एषा पूर्णी प्रधाना न भवति अपि तु गौणा भवति प्राधान्यं कथं भवति इति किञ्चित् अधुना ज्ञातवन्तः स्मः कदाचित् पूर्णतया अपि ज्ञातवन्तः स्मः अथवा यदि काचित् तत्र संशीतिः अवशिष्टा स्यात् तर्हि अग्रे पठिष्यमाणेन विवरणेन सर्वोऽपि स्पष्टः विषयः भविष्यति भवतु तर्हि स्त्रिया पुंवदिति सूत्रे अपूर्णीति सूत्रे च प्रधानपूर्णी ग्रहणं कर्तव्यम् इत्यर्थः नाम तत्र अपूर्णी प्रमाण्योः इति स्त्रिया पुंवदिति सूत्रे निषेधप्रसङ्गे यदुक्तं तत्र कीदृशपूरण्यां परतः इति चेत् तत्र प्रधानापूर्णी यदा परतः भवति तदैव
अपि च अपूर्णी प्रमाण्यो इत्यत्रापि कीदृशपूरण्यन्तात् अपु इत्येतत् प्रधाना पूर्णीया भवति तादृश्यन्तात् तत्र अप् प्रत्ययः वक्तव्यः एवं खलु। तत्र यत्र तु प्रधाना पूर्णी न भवति तत्र किमित्युच्यते प्रतिषेध पुंवद्भावस्य प्रतिषेधोऽपि न भवति अप्रत्ययोऽपि न भवति। अन्यः एव कश्चन प्रत्ययः अग्रे समासान्तः पठिष्यते यत्र गौणी पूर्णी भवति इति बुद्धौ स्थापनी भवतु। अग्रे कथयति व्याख्याता ननु कल्याणी पञ्चमा रात्रयः इत्यत्र पञ्चम्याः रात्रेः समस्यमान पदार्थत्वात् कथं प्राधान्यम् इति शङ्क्यते। कुतः बहुव्रीहेः अन्यपदार्थप्रधानत्वात्। बहुव्रीहौ तु अन्यपदार्थप्रधानत्वं भवति खलु। अतः पञ्चमी इति या पूर्णी वर्तते नाम पूर्णप्रत्यान्ता या संख्या वर्तते एवं खलु, तत्र तस्याः प्राधान्यं कथं भवेत्। यद्यपि अयं विषयः किञ्चित् चर्चितः ग्रन्थकारेण वार्तिकस्य अपेक्षां मनसि निधाय इतोपि उच्यमानः वर्तते सः विषयः। तत्र किं रात्रिः पूर्णी वाच्या चेत् उक्तोदाहरणे मुख्या इति मूले उक्तम्। नाम या रात्रिः वर्तते सा रात्रिः पूर्णी यदि वक्तव्या, यथा तत्र कल्याणी पञ्चमी यासां सा पञ्चमी इति सा पूर्णी एव अस्ति। सा पूर्णी वाच्या चेत् उक्तोदाहरणे नाम किम् उदाहरणमुक्तम् कल्याणी पञ्चमा रात्रयः इति उदाहरणे सा पञ्चमी मुख्या एव भवति इति पङ्क्तेः समन्वयनं कुर्वन् अस्याः पङ्क्तेः समन्वयनं कुर्वन् अग्रे कथयति कल्याणी पञ्चमा रात्रयः इत्युक्तोदाहरणे पञ्चानां पूर्णी रात्रिः या वर्तते सा रात्रिः समस्यमान पञ्चमी पदार्थत्वे अपि नाम तस्याः समासः क्रियमाणः वर्तते। सा नाम बहुव्रीहौ समासं प्राप्स्यते सा पञ्चमी इति शब्दः पदार्थत्वेपि अन्यपदार्थसमुदाय घटकतया। तदेव एषः विषयः पूर्वमपि उक्तः अधुनापि उच्यमानः वर्तते। नाम सः अन्यपदार्थः कः वर्तते तत्र अन्यपदार्थसमुदायघटकतया नाम यः समुदायः वर्तते पञ्चमीनां रात्रीणां यः पञ्चरात्रीणां नाम यासां रात्रीणां पञ्चमी कल्याणी वर्तते तासां रात्रीणाम् अन्यपदार्थः समुदायरूपः यः वर्तते खलु समुदायघटकतया बहुव्रीहि समासवाच्यापि नाम बहुव्रीहि समासे सा समासेन सा तस्याः वाच्यत्वम् अस्ति तथापि नाम बहुव्रीहि समासे सा वर्तते तथापि वाच्यापि भवति इति कृत्वा नाम बहुव्रीहि समासवाच्यापि भवति इति कृत्वा मुख्या भवति इत्यर्थः। तस्याः समुदाये नाम रात्रीणां यः समुदायः वर्तते तस्मिन् समुदाये तस्याः पञ्चम्याः अन्तर्भावात् तस्याः मुख्यत्वं वर्तते। यद्यपि अन्यपदार्थत्वं न स्यात् परन्तु अन्यपदार्थे अन्तर्भावः तस्याः वर्तते। यथा सर्वादौ सर्वादीनि इत्यत्र सर्वशब्दस्य सर्वादिगणे अन्तर्भावः यथा एवं कल्याणी पञ्चमा इत्यत्र पञ्चमी इत्यस्य तासां रात्रीणां समुदाये अन्तर्भावः भवति इत्यर्थः। कृत्वा मुख्या भवति इत्यर्थः। अतः एषा पञ्चमी कल्याणी पञ्चमा इत्यत्र पञ्चमी या वर्तते सा मुख्या एव अस्ति। कुतः यतः रात्रीणां समुदाये तस्याः अन्तर्भावः वर्तते। कथयति उद्भूतावयवस्य तत्र इतोपि तदेव पूर्वम् उक्तं विषयम् अधुना प्रकृते पुनः पुष्टीकुर्वन् अथवा दृढीकुर्वन् इतोपि स्मारयन् विषयस्य स्पष्टतां कुर्वन् अस्ति ग्रन्थकारः। किम् उद्भूतावयवस्य रात्रिसमुदायस्य नाम रात्रिसमुदायः कः अवयवानामेव समुदायः खलु। कीदृशाः अवयवाः ये अवयवाः तत्र उद्भूताः वर्तन्ते नाम तत्र जाताः वर्तन्ते अथवा उत्पन्नाः वर्तन्ते यतः समुदाय तत्र अवयवानाम् एव समूहः समुदायः भवति खलु।
यत्र अवयवाः एव न सन्ति सः कथं समुदायः? अतः उद्भूतावयवस्य रात्रिसमुदायस्य प्रधानत्वेपि तद्घटकतया नाम तस्मिन् तिष्ठति सा पञ्चमी रात्रि तस्मिन् समुदाये तद्घटकतया यथा प्रथमाद्याः चतस्रः रात्रयः समासाभिधेयाः एवं पञ्चमी अपि रात्रिः समासाभिधेया भवति इति समस्यमान पञ्चमी पदार्थस्य अन्यपदार्थानुप्रवेशात् प्राधान्यम् अस्ति इति भावः। सः एव विषयः अस्ति, नूतनं किमपि नास्ति। नाम पञ्चमी इति नाम पञ्चसु रात्रिषु यथा अन्याः चतस्रः रात्रयः नाम तस्मिन् समुदाये अन्यः पदार्थः कः? तासां समुदायः। अन्यः कश्चन तदेव कल्याणी पञ्चमा यासां रात्रिणां तासां रात्रिणां समुदायः खलु। नाम ताः रात्रयः एव तत्र अन्यपदार्थत्वेन परिगण्यन्ते। रात्रयः नाम रात्रिणां समुदायः। अतः तत्र यथा अन्याः चतस्रः रात्रयः अन्तर्भवन्ति तद्वत् पञ्चमी अपि रात्रि तत्र अन्तर्भवति। अतः पञ्चम्याः रात्रेः तस्मिन् समुदाये अन्तर्भावत्वात् समासाभिधेयत्वात् नाम समासात् उक्तत्वात् तस्याः अपि मुख्यत्वं वर्तते, प्राधान्यं वर्तते, गौणत्वं न वर्तते इत्यर्थः। एवं खलु। अतः प्रकृते कल्याणी पञ्चमा इत्यत्र पञ्चमी इति तत्र या रात्रिः वर्तते पूर्णी सा रात्रि मुख्या वर्तते, गौणा न वर्तते। अतः एव समासनिषेधः वर्तते। चिन्तनं कर्तव्यं, पुनः पुनः पठनीयम्, अवगम्यते। अस्तु, कथयति अग्रे। अन्यत्र त्विति नाम अन्यत्र तु नाम अन्यत्र नाम क्व? यत्र एषा पूरणी प्रधाना न भवति नाम मुख्या न भवति, तत्र तु काचित् विशिष्टा व्यवस्था। तत्र पुंवदभावनिषेधोऽपि न भवति इति एकः विषयः, अपि च समासान्तः अपप्रत्ययोऽपि न भवति इति अपरः विषयः। नाम वार्तिकेन तत्र व्यवस्था कृता। पुंवदभावप्रतिषेधः अप्रत्ययश्च प्रधानपूर्ण्यामेव। नाम अप्रत्ययविधानं पुंवदभावनिषेधश्च इति एतद्द्वयमपि प्रधानपूर्ण्यामेव भवति। नाम प्रधानपूर्ण्याः एव अपप्रत्ययः, प्रधानपूर्ण्यां परतः एव च तत्र पुंवदभावनिषेधोऽपि। तर्हि अन्यत्र तु इदानीं वयम् अग्रे उदाहरणं द्रक्ष्यामः। कल्याणपञ्चमीकः इति उदाहरणम् अस्माभिः साधयिष्यते। तस्मिंश्च उदाहरणे यथा अस्माभिः अधुनैव उदाहरणं चर्चितं, तत्र पञ्चमी इत्यस्य अन्यपदार्थे समुदायरूपे अन्यपदार्थे निवेशत्वात् यथा प्राधान्यं भवति स्म तद्वत् अथवा तत्सदृशं प्राधान्यं कल्याणपञ्चमीकः इत्यत्र न भवति। अतः एव तत्र अपप्रत्ययोऽपि न भवति, अपितु कप् प्रत्ययः भवति। अतः एव तत्र कः इति श्रूयते अन्ते, कल्याणपञ्चमीकः। अपि च न च तत्र पुंवदभावस्य निषेधः भवति, अपितु पुंवदभावः भवत्येव। कल्याणी इति आसीत् कल्याण इति रूपेण तत्र परिवर्तनं भवति। परन्तु तावत् पर्यन्तं गन्तुं काचित् प्रक्रिया अस्ति, कानिचन सूत्राणि अस्माभिः पूर्वमेव पठनीयानि वर्तन्ते। सा का प्रक्रिया, कानिचितानि सूत्राणि तानि इदानीं चर्च्यन्ते। कथयति व्याख्याता किम्? कल्याणपञ्चमीकः पक्षः, तत्र उत्तरपदार्थः कः? पक्षः वर्तते। कल्याणपञ्चमीकः पक्षः इत्यत्र पूरण्याः रात्रेः अन्यपदार्थप्रवेशाभावात् अप्राधान्यात् अप्रत्ययाभावे सति विशेषः वक्ष्यते इत्यर्थः। प्रकृते अन्यपदार्थः कः वर्तते? पक्षः वर्तते। प्राक्तन उदाहरणे अन्यः पदार्थः कः आसीत्? रात्रयः आसन्, नाम रात्रिणां समुदायः आसीत्। प्रकृते तु पक्षः अस्ति। एषः व्यत्यासः बुद्धौ दृढं स्थापनीयः। अस्मिन् व्यत्यासे एव अस्माकम् अग्रे समाधानं लप्स्यते। भवतु तत्र विशेषः वक्ष्यते। विशेषः कः उच्यमानः वर्तते?
विशेषः अस्ति अग्रिमं सूत्रं पञ्चमाध्यायस्य तत्र चतुर्थपादस्य 53 सूत्रं भवति। तत्र सूत्रम् इत्थं वर्तते, नज्रुतश्च इति। पञ्चमाध्यायः वर्तते, चतुर्थपादः वर्तते, सूत्रसङ्ख्या मया उक्ता 53 तदेव अष्टाध्यायीक्रमं पुरस्कृत्य अस्माभिः चिन्तनीयम्। समीचीनम्। सूत्रस्य पदच्छेदः आदौ द्रष्टव्यः। सूत्रे द्वे पदे स्तः, नज्रुतः इति। नदी च ऋतु च इति समाहारद्वन्द्वात् पञ्चमी कथयति व्याख्याता। नद्रुतः पञ्चमी विभक्तेः एकवचनं, नदी च ऋतु च खलु। प्रकृते तत्र नदी शब्देन नदी संज्ञकाः शब्दाः ग्राह्याः खलु। नदी संज्ञा च अस्माभिः शब्दाधिकारे विस्तरेण पठिता। यूस्त्र्याख्यौ नदी इत्यनेन सूत्रेण नदी संज्ञा अस्माभिः पठिता खलु। ततः अग्रिमसूत्रे च तस्याः नियमनम् अस्ति। अतः तदस्माभिः सर्वं पूर्वं पठितं वर्तते। अस्तु, तर्हि सा तत्र नदी शब्देन प्रकृते नदी संज्ञा ग्राह्या, न तु नदी शब्दः ग्राह्यः इति। अस्तु, तर्हि नदी च ऋच्च यण भवति। नदी ऋ अनयोः यण भवति। नदी इति इकारस्य य इति आगच्छति, ऋ तस्मिन् आगत्य मिलति। नज्रुतु इति शब्दः भवति समाहारद्वन्द्वे, तस्य पञ्चमी विभक्तेः एकवचने नज्रुतः इति च इति अव्ययपदं भवति इति खलु। तत्र उरः प्रभृतिभ्यः कपु इति अग्रे वक्ष्यति। भवतु, तस्य सर्वोऽपि विचारः करिष्यते। तत्र कप बहुव्रीहौ समासान्तः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्यादि सर्वम् आयाति, अनुवृत्त्या लभ्यते। भवतु, व्याख्याता कथं नयन् अस्ति इति पश्यामः। अग्रे कथयति, बहुव्रीहौ सत्यक्षणो स्वाङ्गात्रिषचु इत्यतः बहुव्रीहौ इत्यनुवृत्तं पञ्चम्या विपरिणम्यते। एवं खलु। नाम बहुव्रीहेः एवं रीत्या पञ्चमीं स्वीकृत्य तत्र विद्यमानं सप्तम्यन्तम् अत्र आगच्छति इत्यर्थः। तदा आक्षिप्तम् उत्तरपदम् नज्रुद्भ्यां विशेष्यते इति। उत्तरपदं कथम् आक्षिप्यते? सत्यं, नज्रुतः इति पञ्चम्यन्तेन तत्र उत्तरपदं खलु आक्षिप्यते। नद्यन्तं किमपि पदमेव स्यात्। ऋत् इत्यनेन ऋकारान्तं किमपि पदम् एव तत्र पदं पञ्चम्यन्तं हृदन्तं पञ्चम्यन्तं किमपि पदमेव स्यात्। अतः आक्षिप्तम् उत्तरपदं यद् वर्तते तद् नज्रुद्भ्यां नदी इत्यनेन अपि च ऋत् इत्यनेन विशेष्यते। अतः तदन्तविधिः भवति। किञ्च तत्र उरः प्रभृतिभ्यः कप् इत्यतः कप् इत्यनुवर्तते। तदाह नद्युत्तरपदादिति खलु। तत्र नद्युत्तरपदात् ऋदन्तोत्तरपदाच्च बहुव्रीहेः कपु स्यात् इति। बहुव्रीहिः तत्र किं बहुव्रीहेः इति यदा आयातं खलु, तत् पञ्चम्यन्तम् इति आयाति इत्युक्तं खलु।
बहुव्रीहौ सति किं पूर्वं किमुक्तं बहुव्रीहौ इत्यनुवृत्तं पञ्चम्या विपरिणम्यते सत्यं नज्जिरुतः इति पञ्चम्यन्त्येन न उत्तरपदं तेन न आक्षिप्यते परन्तु बहुव्रीहौ इति पञ्चम्यन्तेन यद् अत्र विपरिणामं स्वीकृत्य आगतं बहुव्रीहेः इति तेन प्रकृते उत्तरपदम् आक्षिप्यते बहुव्रीहौ उत्तरपदं भवति एकं पूर्वपदं भवति अतः तस्य बहुव्रीहेः तत्र तस्मात् बहुव्रीहेः तत्र कप् प्रत्ययः भवति इति खलु उक्तं तर्हि कीदृशात् बहुव्रीहेः कप् प्रत्ययत्वं भवति नाम यः बहुव्रीहिः यस्य बहुव्रीहेः अन्ते नदीसंज्ञकः कश्चन शब्दः भवति अथवा रुदन्तः ऋकारान्तः कश्चन शब्दः भवति तादृशात् बहुव्रीहेः कप् प्रत्ययः भवति अतः युक्त्या अत्र उत्तरपदत्वम् आक्षिप्यते न चात्र उत्तरपदे इति अधिकारः वर्तते इति शङ्कनीयम् उत्तरपदे इति अधिकारस्तु षष्ठाध्याये भवति अयं तु पञ्चमाध्यायः अयं नाम नज्जुतश्च इति पञ्चमाध्यायस्य व्यवस्था उच्यमाना वर्तते अतः अष्टाध्याय्याः कर्मम् अवश्यं बुद्धौ कृत्वैव कौमुदी पठनीया अन्यथा अत्र भ्रमः भवति अस्तु अतः अयं सूत्रार्थः लब्धः किं नद्युत्तरपदात् नाम तादृशः बहुव्रीहिः यस्य बहुव्रीहेः उत्तरपदं नदी संज्ञकं भवति अपि च रुदन्तात् रुदन्तोत्तरपदाच्च यस्य पदस्य अन्ते ऋत् इति भवति नाम ह्रस्व ऋकारः भवति तादृशात् बहुव्रीहेः कप् इति समासान्तप्रत्ययः भवति व्याख्याता कथयति नद्यन्तोत्तरपदात् इत्यर्थः नद्युत्तरपदात् इति नाम नद्यन्तोत्तरपदात् तत्र नदी संज्ञकः यस्य अन्ते वर्तते तादृश उत्तरपदात् बहुव्रीहेः कप् प्रत्ययः भवति तद्धितः समासान्तश्च इत्यपि बोध्यम् सः कप् तद्धिताधिकारे पठितः इति कृत्वा सः तद्धितसंज्ञकः अपि अस्ति पुनः तद्धिताधिकारे अवान्तराधिकारः यः वर्तते समासान्ताः इति कृत्वा समासान्तत्वम् अपि तस्य भवति इत्यर्थः अस्तु कप् प्रत्ययविधायकं सूत्रमिदं पठितम् तत्र कथयति अग्रे तथा च कल्याणी पञ्चमी यस्य पक्षस्य इति विग्रहे बहुव्रीहौ सति व्यपदेशिवत्वेन व्यपदेशिवद्भावः भवति नाम स एव आद्यः स एव मध्यमः स एव अन्त्यः नाम स एक एव स्वस्य एव आद्यः स स्वयमेव मध्यमः स स्वयमेव अन्तिमः इति व्यपदेशिवद्भावमादाय क्व कल्याणी पञ्चमी यस्य पक्षस्य इति विग्रहे बहुव्रीहि वर्तते खलु तर्हि कल्याणीषु पञ्चमीषु अनेकमन्यपदार्थे इति बहुव्रीहि समासः प्रातिसंज्ञासु लुक कल्याणी पञ्चमी इति बहुव्रीहौ सति व्यपदेशिवत्वेन पञ्चम्युत्तरपदस्य तर्हि प्रकृते व्यपदेशिवद्भावेन पञ्चम्युत्तरपदत्वम् अत्र अस्ति कस्य पञ्चम्युत्तरपदस्य नद्यन्तत्वात् उत्तरपदक बहुव्रीहेः नाम प्रकृते पञ्चमी इति तस्य नदीसंज्ञा वर्तते इति कृत्वा अपि च तद् उत्तरपदत्वेन अपि वर्तते अपि च प्रकृते बहुव्रीहि इति समासोऽपि वर्तते अपि च व्यपदेशिवद्भावेन तत्र उत्तरपदत्वं स्वीकृतं वर्तते पञ्चम्युत्तरपदस्य नद्यन्तत्वात् उत्तरपदक बहुव्रीहेः नाम उत्तरपदक बहुव्रीहिः एषः वर्तते खलु कप् इति भावः कप् इति प्रत्ययः प्रकृते विधीयते अतः का स्थितिः जायते कल्याणी पञ्चमी कपु इति अग्रे कथयति नद्यन्तात् बहुव्रीहेः इति न व्याख्यातम् तत्र किञ्चित् स्पष्टता कर्तव्या नाम सूत्रार्थः कथं कृतः नद्युत्तरपदात् इति सूत्रार्थः कृतः परन्तु नद्यन्तात् बहुव्रीहेः इति तु सूत्रार्थः न कृतः
किमर्थं नद्यन्तात् बहुव्रीहेः इति साक्षादेव नोक्तम् किमर्थं नद्युत्तरपदात् इति उच्यमानं वर्तते इति चेत् तत्र कथयति बहुधीवरी इति बहुव्रीहेः बहवः धीवानः सन्ति यस्याः इति तत्र वनोरच इत्यादि सूत्रपठनसमये स्त्रीप्रत्ययप्रकरणे बहुधीवरी इति रूपम् अस्माभिः साधितमासीत् तत् भवन्तः स्मरेयुः इति कृत्वा अत्रत्यस्य विचारस्यापि अवगमने क्लेशो नास्ति। बहुधीवरी इति बहुव्रीहेः नद्यन्तत्वात् कबापत्तेः नाम यदि नद्यन्तात् बहुव्रीहेः इत्युच्यते तर्हि बहुधीवरी इति यः बहुव्रीहौ सम्पन्नः यः शब्दः तस्य नद्यन्तत्वं वर्तते नद्यन्तत्वात् तत्रापि कप् स्यात् यदि तर्हि बहुधीवरीकः इति अनिष्टः प्रयोगः स्यात् प्रयोगस्तु कः अपेक्षितः बहुधीवरी इत्येव अपेक्षितः। यदा तु अग्रे कथयति नद्यन्तोत्तरपदात् इति व्याख्यानं क्रियते नाम यथा तत्र सूत्रार्थः कृत एव अस्ति नद्युत्तरपदात् अर्थात् नद्यन्तोत्तरपदात् इत्येव तस्य अर्थः। एवं रीत्या यदा व्याख्यानं क्रियते सूत्रस्य नाम एवं रीत्या यदा अर्थः क्रियते तदा तु दोषो नास्ति एवं खलु नद्यन्तोत्तरपदात् इति तदा पश्यन्तु किम् उक्तम् धीवन् शब्दस्य उत्तरपदस्य नकारान्तत्वेन बहुधीवरी इत्यत्र उत्तरपदं किम् धीवन् इति नकारान्तः सः नकारान्तत्वात् तत्र भवति धीवन् शब्दस्य उत्तरपदस्य बहुधीवरी इत्यत्र उत्तरपदं धीवन् न तु धीवरी तत्तु अनन्तरं तस्य नकारस्य र इति आदेशं कृत्वा तदनन्तरं तत्र ङीपम् आनीय ततः धीवरी इति सिद्ध्यति। धीवरी इत्यस्य तु धीवरी इत्यस्य तु तत्र समासापन्नस्य बहुधीवरी इत्यस्य तु तत्र नद्यन्तत्वं वर्तते परन्तु नद्यन्तोत्तरपदत्वं तस्य नास्ति कुतः यतः तत्र उत्तरपदं वर्तते धीवन् इति अतः धीवन् शब्दस्य उत्तरपदस्य नकारान्तत्वेन नदीत्वाभावात् इति शब्देन्दुशेखरे विस्तरः नाम तत्र धीवन् इति शब्दः तत्र अन्ते वर्तते स तु नकारान्तत्वं भजते नकारान्तत्वात् तस्य नद्यन्तोत्तरपदत्वं नास्ति। आम् नद्यन्तत्वं वर्तते नद्यन्तोत्तरपदत्वं भिन्नं नद्यन्तत्वं भिन्नं तत्र यदा अत्र व्याख्यानं प्रकृते कृतं किं नद्यन्तोत्तरपदात् तत्र कप् भवति तर्हि बहुधीवरी इति तु नद्यन्तोत्तरपदं नास्ति नद्यन्तोत्तरपद बहुव्रीहिः सः नास्ति स तु धीवन् इति नकारान्तोत्तरपद बहुव्रीहिः वर्तते अतः तत्र कप् न भवति अतः बहुधीवरीकः इति न भवति इति शब्देन्दुशेखरे नागेशभट्टेन सह विचारः प्रतिपादितः वर्तते। भवतु अस्माकं यदि तत्र स्पष्टता जायमाना अस्ति बुद्धौ स्थापनीयं यदि न जायमानः वर्तते तर्हि उद्ग्रन्थस्थः अयं विषयः त्यक्तुमपि शक्यते नास्ति क्लेशः। भवतु कुतः यत् प्रकृतिमूले एव न चर्चितः इति कृत्वा त्यक्तुमपि शक्यते परन्तु अस्माभिः स्त्रीप्रत्ययप्रकरणे बहुधीवरी इति शब्दः सम्यक् आलोचितः वर्तते कृत्वा निश्चयेन अवगन्तुं शक्नुमः न अवगन्तुं शक्नुमः इति तु न स्यात्। अस्तु तर्हि कप् विहितः का स्थितिः जाता कल्याणी पंचमी का इति स्थितिः जाता ततः मूले किमुच्यते पुंवद्भावः नाम पुंवद्भावः भवति इति कुतः अग्रे प्रतिपादयति व्याख्याता किं पूरण्याः रात्रेः समासवाच्यत्वाभावेन निषेधाभावादिति भावः नाम पूर्णी प्रकृतया रात्रि वर्तते का पंचमी सा समासवाच्या नास्ति नाम अन्यपदार्थः यः नाम अन्यपदार्थे यः समासः कृतः वर्तते तेन समासेन सा वाच्या नास्ति यथा गत उदाहरणे पंचमी वाच्या आसीत् तद्वत् एषा वाच्या नास्ति अतः एषा मुख्या नास्ति एषा गौणा अस्ति इति कृत्वा तत्र वार्तिकं यद् पठितं किं पुंवद्भावप्रतिषेधोऽप्यत्र पुंवद्भावप्रतिषेधः अप्रत्ययस्य प्रधानपूर्ण्यामेव तर्हि प्रकृते तु पंचमी या वर्तते प्रधानपूर्णी नास्ति नाम तादृशपूर्णार्थकप्रत्ययान्तशब्दः नास्ति यः प्रधानः स्यात् अयं तु गौणः वर्तते अतः
प्रकृते पुंवदभावनिषेधो न प्रवर्तते अपि तु पुंवदभावः भवत्येव। अतः कल्याणपञ्चमीका इति स्थितिः भवति। इत्यस्यां स्थितौ अत्र पुनरपि विचारः करिष्यते। नाम तत्र अत्र विद्यमानायाः पञ्चम्याः गौणत्वे पुनरपि आक्षेपः करिष्यते। सः आक्षेपः पश्चात् परन्तु ततः पूर्वम् अन्यस्य कस्यचित् अनिष्टस्य प्राप्तिः अत्र जायमाना वर्तते। तस्य अनिष्टस्य प्रकृते उपस्थितिः करिष्यते। तस्याः उपस्थितेः अथवा तस्य अनिष्टस्य निवारणं विधाय पुनः प्रकृते चर्चा करिष्यते। नाम गौणत्वं प्रकृते पञ्चम्याः कथं वर्तते, पूरण्याः गौणत्वं कथं वर्तते तद् पुनरपि चर्चा तत्र करिष्यते। परन्तु मध्ये कश्चन अनिष्टः प्राप्यमाणः वर्तते। कः सः अनिष्टः? नाम प्रकृतप्रयोगे अनिष्टः, अन्यत्र तु इष्टत्वम् अस्ति एव। प्रकृतप्रयोगे अनिष्टत्वम्, अन्यत्र तु इष्टत्वं भवत्येव। अस्तु, सः तत् किम् अनिष्टत्वम् इति चेत् आरभते। किं? केणः, के अणः इति इदं विधानं तत्र सप्तमाध्यायस्य चतुर्थपादस्य चतुर्दशं सूत्रं भवति। तत्र प्रथमं पदं भवति के, द्वितीयं पदं भवति अणः। त्रयोदशं सप्तमाध्यायस्य चतुर्थपादस्य त्रयोदशम् इति सूत्रं भवति। तत्र सूत्राणां क्रमः कथं वर्तते? ऋतश्च संयोगादेर्गुणः ऋच्छद्रुतां श्रुद्रुतां ह्रस्वो वा केणः न कपि आपोन्यतरस्यां ऋदृशोङि गुणः इत्याद्येवं तत्र क्रमः वर्तते, कश्चन सूत्रक्रमः। अस्तु, तर्हि तत्र के इति क इति शब्दस्य तत्र सप्तमी विभक्तेः एकवचनम् अस्ति। अणः इति षष्ठी विभक्तेः एकवचनम् अस्ति। तत्र कथयति व्याख्याता तस्य तत्र किमुच्यमानं वर्तते? श्रुद्रूप्रां ह्रस्वो वा इति इत्यतः ह्रस्वः इत्यस्य अनुवर्तनं भवति। सूत्रार्थः कृतः। कथं कृतः? तत्र के परे अणः ह्रस्वः स्यात् इति मूले सूत्रार्थः कृतः। नाम ककारे परे अथवा के इत्याख्ये प्रत्यये परतः तत्र अणः ह्रस्वः भवति। प्रत्ययो वा अथवा यः कोऽपि वा तत्र के परतः अणः ह्रस्वः भवति इति। तर्हि ह्रस्वः इति तु सूत्रे नास्ति चेत् गतसूत्रमेव वर्तते श्रुद्रूप्रां ह्रस्वो वा इत्यस्मात् सूत्रात् ह्रस्वः अनुवर्तते इत्यर्थः। अङ्गस्य इति अधिकारे इदं सूत्रं पठितं वर्तते, तदपि स्मर्तव्यम्। एवं खलु? अतः प्रकृते इति प्राप्ते इति कथयति। नाम ह्रस्वः प्राप्तः क्व? अस्माकम् उदाहरणे कुत्र वर्तते? कल्याणपञ्चमी कपायः क लब्धः वर्तते। कप् च केन कृतः? नद्युरुतश्च इत्यनेन सूत्रेण कृतः। अतः तादृशे के परतः पञ्चमी इत्यत्र विद्यमानः यः ई अण्, तस्य ई रूपस्य अणः ह्रस्वः प्राप्तः। स तु नापेक्षितः। सः ह्रस्वः स्यात् यदि कल्याणी पञ्चमिकः इति अनिष्टप्रयोगः स्यात्। प्रयोगस्तु अपेक्षितः कल्याणपञ्चमीकः इति दीर्घ ईकारयुक्त एव प्रयोगः अपेक्षितः। तर्हि किं कार्यं? तर्हि तत्रैव अष्टाध्याय्यां विद्यमानेन अग्रिमेण सूत्रेण तत्र अस्य उपचारः कर्तव्यः। स च उपचारः वर्तते न कपि इति। तत्र न इति अव्ययपदं भवति। कपि इति सप्तमी, कप् इत्यस्य सप्तमी विभक्तेः एकवचनं भवति। केणः इत्यस्मात् सूत्रात् अणः इत्यनुवर्तते। श्रुद्रूप्रां ह्रस्वो वा
इत्यस्मात् श्रुद्रूप्रां ह्रस्व वा इत्यस्मात् सूत्रात् ह्रस्वः इति अनुवर्तते एवं किल। अङ्गस्य इत्यस्मिन् अधिकारे अयम् अपि विधिः भवति कुतः यतः तत्र केणः इत्यस्मात् अग्रिमम् एव इदं सूत्रं वर्तते एवं खलु। किमुक्तम् अणो ह्रस्व इति सूत्रार्थः कृतः। कपि परे अणः ह्रस्वः न स्यात् केणः इत्यतः तदेव उक्तः एव सः विचारः। व्याख्यातुः पङ्क्तिं पठन् अस्मि। केणः इत्यतः श्रुद्रूप्राम् इत्यतश्च तदनुवृत्तेरिति भावः। नाम अणः केणः इत्यतः अनुवृत्तः, ह्रस्वश्च तद् गतसूत्रादनुवृत्तः इत्यर्थः एवं खलु। अतः कपि परतः ह्रस्वो न भवति। अतः कल्याणी पञ्चमीकः इत्यत्र मी मकारोत्तरप्रति ईकारः तथैव तिष्ठति, तस्य ह्रस्वविधानं न भवति इत्यर्थः एवं किल। तत्रोच्यते किमुच्यते अग्रे पुनः इदानीं तस्य नाम पञ्चम्याः पूरण्या पञ्चमीति पूरण्याः गौणत्वे पुनः आपत्तिः प्रकट्यते पूर्वपक्षिणः। किमुच्यते ननु कल्याणी पञ्चमीकः पक्षः इति उदाहरणं वर्तते। तत्र अन्यपदार्थः पक्षः इत्यत्र 15 अहोरात्रात्मके पक्षे एकस्मिन् पक्षे 15 अहोरात्राः भवन्ति खलु। अहोरात्रात्मके पक्षे अन्यपदार्थे पञ्चम्याः रात्रेः प्रवेशात् प्राधान्यं दुर्वारं खलु इत्यत आह। किमाह तत्तु अनन्तरं पश्यामः, परन्तु पूर्वपक्षी किं वदन्नस्ति तत् सम्यक् अवगच्छामः। पक्षः कीदृशः पक्षः? कल्याण पञ्चमीकः पक्षः। नाम कल्याणी पञ्चमी वर्तते यस्मिन् पक्षे, नाम कल्याणी पञ्चमी रात्रि कल्याणी वर्तते यस्मिन् पक्षे सः पक्षः कल्याण पञ्चमीकः खलु। अतः पक्षे 15 अहोरात्राः भवन्ति खलु। 15 अहोरात्राः भवन्ति इति कृत्वा तेषु 15 अहोरात्रेषु तत्र पञ्चमी रात्रिः अपि अन्तर्भवति खलु। अतः पञ्चम्याः रात्रेः पक्षे अन्तर्भावत्वात्, नाम पक्षः का अन्यपदार्थे अन्तर्भावत्वात् पञ्चम्याः रात्रेः तत्र प्रवेशः भवत्येव खलु इति कृत्वा तस्याः प्राधान्यं भवत्येव खलु। तर्हि प्राधान्ये सति प्रकृतेपि पुंवद्भावः स्यादेव खलु चेत् इति पुनः पूर्वपक्षे उत्थापिते सति उच्यते समाधानं किम्? अत्र तिरोहितेति। नाम अत्र किं मूले का पंक्तिः अस्ति? अत्र तिरोहितावयवभेदस्य पक्षस्य अन्यपदार्थतया रात्रिः अप्रधानम्। किमुच्यते? व्याख्यात्र रात्रेः तत्प्रवेशाभावात् अप्राधान्यम् इति भावः। भाष्ये एवम् उदाहरणम् एव अत्र लिङ्गम्। नाम भाष्ये एव कल्याणी पञ्चमीकः कल्याण पञ्चमीकः इति उदाहृतं वर्तते। भोः सत्यं भवता यद्यपि सत्यमेव उक्तम्, परन्तु तत्र तिरोहितावयवभेदस्य पक्षस्य, तत्र तिरोहितावयवभेदः कः वर्तते? पक्षः तत्र अन्यपदार्थतया अस्माभिः अवगन्तव्यः। तिरोहितः अवयवानां भेदः यस्मिन् तादृशः अवयवभेदः तत्र वर्तते। कः? पक्षः वर्तते। नाम तिरोहितः वर्तते, नाम तिरस्कृतः वर्तते। कः? अवयवभेदः। नाम तत्र रात्रीणाम् अवयवभेदः न प्राधान्येन स्वीक्रियते। भवेयुर्नाम तत्र 15 रात्रयः 15 दिनानि वा क्व पक्षे, तथापि तत्र सः अवयवभेदः तत्र न परिगण्यते।
किं भोः क्वचित् परिगण्यते क्वचित् न परिगण्यते इति कथम् उच्यते भवता? कल्याणी पञ्चमाः रात्रयः इति साधनीयं, तत्र पुंवद्भावनिषेधः साधनीयः आसीत् इति कृत्वा तत्र रात्रयः अन्यपदार्थ रात्रिणां समुदायः यः अन्यपदार्थः वर्तते तत्र पञ्चम्याः रात्रेः अन्तर्भावः भवता स्वीकृतः, परन्तु प्रकृते पक्षे तेषाम् अन्तर्भावः न स्वीक्रियमाणः वर्तते, तत्र अवयवाः तिरोहिताः वर्तन्ते इति कृत्वा तेषां तत्र तिरोहितत्वात् स्वीकारः न क्रियमाणः वर्तते, पक्षस्य एव तत्र अन्यपदार्थत्वं स्वीक्रियमाणं वर्तते, पक्षे रात्रेः अवयवभूतायाः पञ्चम्याः रात्रेः अन्तर्भावः भवता न स्वीक्रियमाणः वर्तते इत्यत्र किं प्रमाणम्? तत्र कथयन्नस्ति व्याख्याता इतोपि स्पष्टं कुर्वन्। किं? भाष्ये एवम् उदाहरणम् एव तत्र लिङ्गम्। नाम यदा अन्यपदार्थत्वेन तत्र पक्षः गृहीतः भवति तदा तत्र अवयव उद्भूतावयवानां परिगणनं न क्रियते अन्यपदार्थे इति भाष्यस्य तत्र कल्याणपञ्चमीकः इति भाष्ये उदाहृत कल्याणपञ्चमीकः पक्षः इति उदाहृतम् उदाहरणमेव तत्र प्रमाणं भवति इत्यर्थः। अतः अत्र चिन्तनं कुर्वन्तु, चिन्तनं यस्य तस्य एव अधीने विचारोऽपि वर्तते। एवं खलु? अग्रे कथयति व्याख्याता। किम्? रुदन्तोत्तरपदात्मकम् उदाहरति कुत्र? नद्युतश्च इत्यत्र। एवं खलु? नाम कप प्रत्ययः खलु तेन विहितः। इदानीं तत्र प्रसङ्गवशात् कप प्रत्ययस्य नद्युतश्च इत्यस्य समग्रमपि विचारमत्रैव समापयति। किम्? उदाहृतं बहुकर्तृकः। कथं तस्य विग्रहः? बहवः कर्तारः यस्य सः बहुकर्तृकः कार्यक्रमः। तत्र कार्यक्रमः इत्यादिकमपि अन्यपदार्थत्वेन अन्तर्भावयितुं शक्यते। अतः तत्र बहुकर्तृ बहवः कर्तारः इति लौकिकविग्रहः, बहुजस् कर्तृजस् इति अलौकिकविग्रहः, बहुकर्तृ इति इत्यस्मात् तत्र नद्युतश्च इत्यनेन कप् प्रत्ययः भवति। बहुकर्तृकः अयं कार्यक्रमः बहुकर्तृकः वर्तते। कुतः? यतः अत्र बहवः कर्तारः वर्तन्ते इति कृत्वा अयं कार्यक्रमः बहुकर्तृकः कार्यक्रमः वर्तते। अतः रुदन्तात् बहुव्रीहेः कपः इदम् उदाहरणं दत्तम् इति एतावता अस्माभिः तत्र स्त्रियाः पुंवद्भाषिते सूत्रे यः निषेधः उक्तः, यद् निषेधद्वयमुक्तम् अपूर्णी प्रियादिषु, नाम पूर्ण्यां प्रत्यये परतः न भवति पुंवद्भावः, अपि च प्रियादिषु परतः प्रियादिगणपठितेषु शब्देषु परतः अपि पुंवद्भावो न भवति इति यद्ुक्तम्, तत्र एकः निषेधः केवलः एतावत्पर्यन्तम् अस्माभिः पठितः वर्तते अपूर्ण्याम्। इदानीम् अप्रियादिषु इत्यस्य निषेधः अस्माभिः अग्रिमपाठे पठिष्यते। तावता भवतु मङ्गलम्। मुनित्रयम् नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयम् विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।